श्रीयतिराज विंशति। यस्तुतिं यतिपतिप्रसादिनीं व्याजहारयतिराजविंशतिं तं प्रपन्नजनचातकाम्बुदं नौमि सौम्यवरयोगिपुङ्गवम्। श्रीमाधवाङ्घ्रिजलजद्वयनित्यसेवा प्रेमाविलाशय पराङ्कुशपादभक्तं कामादिदोषहरमात्मपदाश्रितानां रामानुजं यतिपतिं प्रणमामि मूर्ध्ना। श्रीरङ्गराजचरणाम्बुजराजहंसं श्रीमत्पराङ्कुशपदाम्बुजभृङ्गराजं श्रीभट्टनाथपरकालमुखाब्जमित्रं श्रीवत्सचिन्नशरणं यतिराजमीडे। वाचा यतीन्द्रमनसा वपुषा च युष्मत्पादारविन्दयुगलं भजतां गुरूणां कुराधिनाथ कुरुकेशमुखाद्यपुंसां पादानुचिन्तनपरः सततं भवेयम्। नित्यं यतीन्द्र तव दिव्यवपुस्मृतौ मे सक्तं मनो भवतु वाग्गुणकीर्तनेऽसौ। कृत्यञ्च दास्यकरणे तु करद्वयस्य वृत्यन्तरेस्तु विमुखं करणत्रयञ्च। अष्टाक्षराख्यमनुराजपदत्रयार्थनिष्ठां ममात्र वितराद्य यतीन्द्रनाथ। शिष्टाग्रगण्यजनसेव्य भवत्पदाब्जे हृष्टास्तु नित्यमनुभूय ममास्य बुद्धिः। अल्पापि मे न भवदीयपदाब्जभक्तिः शब्दादिभोगरुचिरन्वह मेधतेह। मत्पापमेव हि निधानममुष्यनान्यत् तद्वारयार्य यतिराजदयैकसिन्धो। वृत्त्या पशुर्नरवपुस्त्वहमीदृशोऽपि श्रुत्यादिसिद्धनिखिलात्मगुणाश्रयोऽयम्। इत्यादरेण कृतिनोऽपि मिथ प्रवक्तुम् अद्यापि वञ्चनपरोऽत्र यतीन्द्रवर्ते। दुःखावहोऽहमनिशं तव दुष्टचेष्टः शब्दादिभोगनिरतः शरणागताख्यः। त्वत्पादभक्त इव शिष्टजनौघमध्ये मिथ्याचरामि यतिराज ततोऽस्मि मूर्खः। नित्यं त्वहं परिभवामि गुरुं च मन्त्रं तद्देवतामपि न किञ्चिदहो बिभेमि। इत्थं शठोऽप्यशठवत् भवदीयसङ्घे हृष्टश्चरामि यतिराज ततोऽस्मि मूर्खः। हा हन्त हन्त मनसा क्रियया च वाचा योऽहं चरामि सततं त्रिविधापचारान्। सोऽहं तवा प्रियकरः प्रियकृद्वदेव कालं नयामि यतिराज ततोऽस्मि मूर्खः। पापे कृते यदि भवन्ति भयानुतापलज्जा पुनः करणमस्य कथं घटेत। मोहेन मे न भवतीह भयादिलेशः तस्मात् पुनः पुनरघं यतिराज कुर्वे। अन्तर्बहिः सकलवस्तुषु सन्तमीशमन्धः पुरस्थितमिवाहमवीक्षमाणः। कन्दर्पवश्यहृदयः सततं भवामि हन्तत्वदग्रगमनस्य यतीन्द्रनार्हः। तापत्रयी जनितदुःखनिपातिनोऽपि देहस्थितौ मम रुचिस्तु न तन्निवृत्तौ। एतस्य कारणमहो मम पापमेव नाथ त्वमेव हर तद्यतिराज शीघ्रम्। वाचामगोचरमहागुणदेशिकाग्र्यकूराधिनाथ कथिताखिलनैत्यपात्रम् येषोऽहमेव न पुनर्जगतीदृशस्तत् रामानुजार्य करुणैव तु मद्गतिस्ते। शुद्धात्मया मुनगुरूत्तमकूरनाथ भट्टाख्यदेशिक वरोक्तसमस्तनैच्यम्। अद्यास्त्यसङ्कुचितमेव मयीह लोके
तस्माद् यतीन्द्रकरुणैव तु मद्गतिस्ते शब्दादिभोगविषया रुचिरस्मदीया नष्टा भवद्विह भवद्दयया यतीन्द्र त्वद्दासदासगणनाचरमावधौ यः तद्दासतैकरसता विरता ममास्तु श्रुत्यग्रवेद्य निजदिव्यगुणस्वरूपः प्रत्यक्षतामुपगतस्त्विह रङ्गराजः वश्यः सदा भवति ते यतिराज तस्मात् शक्तस्वकीयजनपापविमोचने त्वम् कालत्रयेऽपि करणत्रयनिर्मितातिपापक्रियस्य शरणं भगवत्क्षमैव सा च त्वयैव कमला रमणेऽर्थिता यत् क्षेमः स एव हि यतीन्द्र भवश्रितानाम् श्रीमन्यतीन्द्र तव दिव्यपदाब्जसेवां श्रीशैलनाथ करुणापरिणामदत्ताम् तामन्वहं मम विवर्धय नाथ तस्याः कामं विरुद्धमखिलं च निवर्तय त्वम् विज्ञापनं यदिदमद्य तु मामकीनम् अङ्गीकुरुष्व यतिराजदयाम्बुराशे अज्ञोऽयमात्मगुणलेशविवर्जितश्च तस्मादनन्यशरणो भवतीति मत्वा। इति श्री यतिराजविंशति समाप्तम्।